मम ध्वनिः श्रूयते वा न वा? येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। प्रागेकदेशभ्यो अञ्छन्दसि इति सूत्रं वयं दृष्टवन्तः। तदेव ह्यस्तन अस्माकम् अध्ययनस्य विषयः। सत्यं न? प्रागेकदेश किमिति? किमपि अभवत् षष्ठमाभ्यां ञ च इत्यपि षष्ठाष्टमाभ्याम् ओ सत्यं सत्यं षष्ठाष्टमाभ्यां ञ च इति 1996। अस्तु, अग्रिमं सूत्रमस्ति तत्र मानपश्वङ्कयोः कन्लुकौ च इति सूत्रम्। मानपश्वङ्कयोः कन्लुकौ च इति अग्रिमं सूत्रम्। तत्र षष्ठ अष्टम शब्दाभ्यां क्रमेण कन् लुकौ स्तः। मान शब्दात् कन् इति प्रत्ययः स्वार्थे, अनन्तरं मान इत्यर्थे, मान इति परिमाणं, परिमाणः इत्यर्थः, मापनं, मापनम् इत्यर्थे। षष्ठ शब्दात् मापनम् इत्यर्थे, षष्ठ अष्टम शब्दात् मापनम् इत्यर्थे स्वार्थे कन् प्रत्ययः भवति। पश्वङ्क विषये चेत् तत्र किं भवति? लुक् भवति इत्यर्थः, लुक् भवति। अर्थात् एवं सूत्रस्य विवरणं मानपश्वङ्कयोः कन् लुकौ च। षष्ठाष्टमाभ्याम् इति अनुवर्तते, भागे इति अनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि यथा पूर्वं भवति। तर्हि तत्र परिमाणार्थम् एवं पशु तस्य अङ्गं बोधकं, परिमाणबोधकः अथवा एवं पश्वङ्गबोधकः पूरणप्रत्ययान्त षष्ठ एवं अष्टम शब्दाभ्यां भागे अभिधेये यथाक्रमं कन् प्रत्ययः तथा लुक्, लुक् इति लुक्लोपः, एकत्र कन् प्रत्ययः भवति, अपरत्र लुक्लोपः भवति इति क्रमशः। तत्र माने अर्थे कन् प्रत्ययः भवति, पश्वङ्गार्थे लुक्लोपः भवति इत्यर्थः। तत्र इति सूत्रार्थः। उदाहरणात् वयम् इतोपि स्पष्टं वयं कर्तुं शक्नुमः। षष्ठ अष्टम शब्दाभ्यां क्रमेण कन्लुकौ स्तः माने पश्वङ्के च वाच्ये इति सूत्रार्थः। माने पश्वङ्के च वाच्ये। षष्ठ अष्टम शब्दाभ्यां क्रमेण कन्लुकौ स्तः माने पश्वङ्के च वाच्ये इति सूत्रार्थः। पश्यामः उदाहरणं। षष्ठको भागः इति, षष्ठ शब्दात् कन् प्रत्ययः। षष्ठको भागः मानं चेत्, मानमिति मापनं परिमाणार्थकम्। षष्ठ शब्दः, षष्ठ शब्दात् कन् प्रत्ययः भवति स्वार्थे। कन् प्रत्यये
षष्ठशब्दात् कन् प्रत्ययः भवति नकारस्य संज्ञालोपः षष्ठक षष्ठक इति भवति षष्ठको भागः इति भवति कस्यापि मापनस्य परिमाणस्य षष्ठः भागः इत्यर्थे भवति इति षष्ठकशब्दस्य विषयः तत्रापि यदि तत्र एकं तु कन् प्रत्ययः भवति इति पक्षः अपरः पक्षः उक्तः लुक् तर्हि षष्ठशब्दः प्रत्ययः भवति पूर्वमुक्तमस्ति ञप्रत्ययः अन् प्रत्ययः च भवति षष्ठशब्दात् पूर्वं ह्यः वयं दृष्टवन्तः ञप्रत्ययः अथवा अन् प्रत्ययः भवति तयोः द्वयोः अपि प्रत्यययोः लुक् लोपः भवति तर्हि षष्ठः इति रूपं भवति षष्ठः भागः इत्यर्थे ञ अनन्तरं ञस्य अनः वा लुक् इति षष्ठः इति भवति इति एकं रूपम् अस्ति तदनन्तरं पश्यतु तत्र अष्टमो भागः इति पश्वङ्कं चेत् षष्ठको भागः मानं चेत् अष्टमो भागः पश्वङ्कं चेत् पश्वङ्कविषयः भवति चेत् तत्र अष्टमः इति शब्दात् पश्वङ्कविषयः तर्हि तत्र किमस्ति यदा पशु कस्यचित् प्राणिविशेषः तस्य अष्टमः भागः इत्यर्थे एतत् सर्वं कुत्र प्रयुज्यते इति अधिकज्ञानं नास्ति यदा यागविशेषेषु कदाचित् भवितुम् अर्हति न जानामि अष्टमः भागः तर्हि अष्टमशब्दः अष्टमशब्दात् ञप्रत्ययः ञप्रत्ययस्य लुक् पश्वङ्कविषये लुक् भवति इति उक्तम् अष्टमशब्दात् ञप्रत्ययः लुक् तर्हि अष्टम इति शब्दः भवति लुक् न भवति चेत् अष्टम इति शब्दः भवति वा इति भवति महोदय तत्र अपरं विषये नास्ति वा यदि पश्वङ्गं नास्ति चेत् अष्टमः अस्ति चेत् अष्टमः नास्ति चेत् किं वदामः अष्टमशब्दस्य तत्र पश्यतु अष्टमः इति एकः शब्दः अस्ति तत्र किमस्ति एतद् एष नियमः वैकल्पिकः किमर्थं तत्र ञ भवति चेत् अष्टमः इति रूपं भवति लुक् भवति चेत् अष्टमः इति रूपं भवति तस्मिन् विषये अहम् अग्रे इदानीं वदामि पश्यतु अत्र महाविभाषया सिद्धे लुक् वचनं पूर्वत्र ञ अनौ नित्यौ इति ज्ञापयति अत्र वा इति अस्ति वा इति तु अस्ति एव महाविभाषा तु अस्ति समर्थानां प्रथमाद् वा इति महाविभाषा तु अस्ति तर्हि वा इति तु अस्ति एव विकल्पेन तु भवति विकल्पेन भवति चेत् महाविभाषया सिद्धे अर्थात् लोभः तु भवत्येव तस्य अभावपक्षः तु भवत्येव कारणं वा इति अस्ति खलु प्रत्ययः विकल्पेन भवति तर्हि महाविभाषया सिद्धे लुक् वचनं पुनः लुक् लोभः इति किमर्थं क्रियते पक्षद्वयं तु भवत्येव तर्हि पूर्वत्र ञ अनन्तरम् अन् इति नित्यम् इति तत् ज्ञापयति अर्थात् पूर्वत्र तत्र कुत्र षष्ठाष्टमाभ्यां ञ च इत्यादि स्थानेषु तत्र किं नास्ति इति तत्र वैकल्पिकत्वं नास्ति तत्र ञ न इत्यादिकं किमस्ति तत्र नित्यम् अस्ति इति एतत् ज्ञापयति इत्युक्ते तत्र ञ प्रत्ययस्य विधि अनन्तरम् अन् प्रत्ययस्य विधि च
किं नास्ति, वैकल्पिकं नास्ति इति नित्यविधि अस्ति। तत्र महाविभाषायाः प्रवृत्ति नास्ति इति अत्र एतेन ज्ञापयति आचार्यः। तदेव महाविभाषया सिद्धे लुक् वचनं पूर्वत्र ञ अन् एतौ द्वौ नित्यौ इति ज्ञापयति इत्यर्थः। अर्थात् समर्थानां प्रथमाद् वा इति सूत्रस्य अधिकारः अस्ति। तर्हि ञ तथा अन् अष्टमः इति स्वयं रूपं प्राप्नोति तत्र। कारण ञ तथा अन् इति वा अस्ति खलु, विकल्पविधिः अस्ति। तर्हि तद् वैकल्पिकविधिः अस्ति इति कृत्वा ञ तथा अन् इति न तथा न भवति। प्रत्ययद्वयोः अपि अभावपक्षस्य अष्टमः इति रूपं तु स्वयमेव प्राप्नोति। तस्य कृते अत्र लुक् विधानं कृत्वा विशेषविधिः न कार्या अस्ति। स्वयमेव अष्टमः इति रूपं प्राप्नोति। कारणं तत्र ञ इति विधिः अस्ति, तद् वैकल्पिकविधिः अस्ति, महाविभाषा अस्ति तत्र। तथापि आचार्यः पुनः ञकारस्य ञ प्रत्ययस्य लुक्लोपः विहितः आचार्येण। तस्य कः लाभः? तस्य लाभः नाम तत् लुक् विधानं व्यर्थो भूत्वा तत् ज्ञापकं भवति। कस्य ज्ञापकं भवति? ञ प्रत्ययस्य विधिः अन् प्रत्ययस्य विधिः च नित्यविधिः। तत्र महाविभाषायाः प्रभावः नास्ति इति अत्रत्य एतेन सूत्रेण लुक् करणेन आचार्यः ज्ञापयति इत्यर्थः। तर्हि नित्यपक्षे अष्टमः इति रूपं भवति, लुक् पक्षे अष्टमः इति रूपं भवति। इति रूपद्वयमस्ति। अष्टमः आष्टमः इति रूपं भवति, षष्ठः षष्ठः इति रूपं भवति। मानपश्वङ्गयोः कन्लुकौ च षष्ठाष्टमाभ्यां क्रमेण कन्लुकौ स्तः माने पश्वङ्गे च वाच्ये षष्ठको भागः मानं चेत् अष्टमो भागः पश्वङ्गं चेत् ञस्य अणो वा लुक् चकाराद् यथा प्राप्तं षष्ठः षष्ठः अष्टमः अष्टमः महाविभाषया सिद्धे लुक् वचनं पूर्वत्र ञ अनौ नित्यौ इति ज्ञापयति इत्यर्थः। तावदेव। एकादागिनच्च असहाये इति अग्रिमं सूत्रम्। एकादागिनच्च असहाये एकात् आकिनिच्। तत्र आकिनच् वा आकिनिच् वा? किनिच् इति। आकिनिच् अस्ति, आकिनिच्। तत्र आकिनच् इति दृश्यते। पीडीएफ मध्ये बहु मुद्रणदोषाः सन्ति। एकादागिनच्च असहाये प्रत्ययः अस्ति आकिनिच्। भवन्तः जानन्ति रूपम् एकाकी। एकाकी इति वयं कतिवारं वदामः। तर्हि तत्रत्य प्रत्ययः एषः। तत्रत्य प्रत्ययः अस्ति आकिनिच्। आकिनिच् प्रत्ययान्तः शब्दः अस्ति एकाकी। एकात् कल्लुकौ इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकादि इत्यादि यथा पूर्वं तत्सर्वं भवति। चकारात् तत्र चकारग्रहणेन कन्लुकौ च इति। तत्र पश्यामः असहायः केवलम् एकम् इत्यर्थे तत्र असहायः भवति। तदेव एकमिति असहायः। असहायवाचकात् एकशब्दात् स्वार्थे आकिनिच् प्रत्ययः स्यात् इत्यर्थः। असहायवाचकात् इत्युक्ते असहायवाचकात् इत्युक्ते एकशब्दात् एक इति तत्र असहायत्वं दर्शयति। सः एकाकी अस्ति इति वयं वदामः।
सः एकाकी अस्ति इत्यस्य आशयः नाम किमस्ति? सः एकः अस्ति इति नास्ति। सः एकः अस्ति चेत् सः एकः अस्ति इति वक्तव्यं। सः एकाकी अस्ति इत्युक्ते तस्य सहायकः कोऽपि नास्ति इत्यर्थः तत्र एकस्य। तर्हि तत्र अर्थः असहायवाचकः भवति। असहायवाचकात् एकशब्दात् असहायवाचकात् एकशब्दात् केरलेषु अस्मिन् समये बहु आतपः भवति इति भवन्तः द्रष्टुं शक्नुवन्ति। वर्षा आसीत् न दिनद्वयात् पूर्वं वर्षा आसीत् वर्षापि भवति भो, वर्षा भवति, प्रतिदिनं वर्षा भवति। तद् अर्धघण्टानन्तरं वर्षापि भवितुमर्हति। तद् अत्र किमपि अनप्रेडिक्टेबल अस्ति सर्वं। यदा अत्र कदाचित् वृष्टिः कदाचित् ह्यः वृष्टिः आसीत्। इदानीम् अहम् उपरि उपविष्टः अस्मि, तर्हि दृश्यते बहिः आतपः आयाति। अहं वस्तुतः उत्तरदिशि मुखं कृत्वा उपविष्टः अस्मि। तर्हि मम अयं भागः पूर्वभागः अस्ति, सूर्योदयः जायमानः अस्ति। तर्हि एवं बहु सम्यक् दृश्यते, बहु सम्यक् दृश्यते। अनन्तरं मम गृहस्य पुरतः सर्वं बहु वृक्षाः सन्ति, बहु वृक्षाः सन्ति। नारिकेलस्य चतुर्षु भागेषु अपि वृक्षाः भवन्ति। किञ्चित् वनमिव अस्ति, निसर्गरम्य, पूर्ण ग्रीन् अस्ति। अस्तु, तदेव मध्ये मध्ये अहं बहिः पश्यामि, सम्यक् दृश्यते। तदेव नागपुरम् आगच्छामि तर्हि एतत् सर्वं नष्टं भवति। अधिककालः नास्ति, 4.5 वर्षाणि सन्ति इतोपि अनन्तरम् अत्रैव आगतम्। असहायवाचकाद् एकशब्दाद् स्वार्थे आकिनिच् प्रत्ययः स्यात् इत्यर्थः। अस्तु, पश्यामः। तर्हि तस्य उदाहरणमस्ति एकाकी एककः एकः इति रूपत्रयम्। एकाकी एककः एकः इति रूपत्रयम्। तर्हि तत्र कथं भवति? एकाकी एकशब्दः आकिनिच् इति अस्ति। आकिनिच् इत्यत्र चकारः इत्, इकारः उच्चारणार्थः। तर्हि आकिन् इति अवशिष्यते। आकिन्, एक आकिन्, एक आकिन्, एक आकिन्। यस्य इकारलोपः, एक आकिन्, एकाकिन् इति शब्दः। प्रातिपदिकम् एकाकिन्। प्रथम एकवचने एकाकी इति शब्दः। द्वितीयः कन् प्रत्ययान्तः शब्दः। एकशब्दः कन् प्रत्ययः। एकशब्दात् कन् प्रत्यये नकारस्य लोपे एकक। कन् प्रत्ययस्य लुक् लोपपक्षः एकः। असहायः इत्यर्थः। एकाकी इत्युक्ते तत्र संख्यागणना इति विषयापेक्षया असहायतां दर्शयति इत्यर्थः एकाकी इति शब्दः। एकाकी शब्दः असहायतां दर्शयति। अस्तु, अग्रिमं सूत्रं भूतपूर्वे चरट्। चरट् प्रत्ययविधायकं सूत्रम्। भूतपूर्वे चरट् इति सूत्रं तु श्रुतपूर्वं सूत्रमस्ति समासप्रकरणे। केवल समासप्रकरणे आचार्यः ज्ञापकरूपेण भूतपूर्वे चरट् इति प्रयोगः पूर्वनिपातस्य कृते तत्र उक्तः अस्ति। स्मरति इति मन्ये। तत्र पूर्वं भूतः इति केवल समासः भवति, तर्हि भूतशब्दस्य पूर्वनिपातः भवति इति दर्शयितुं
आचार्यः ज्ञापकरूपेण भूतपूर्वे चरट् इति सूत्रं दर्शयति। पश्यतु, तत्र भूतशब्दः पूर्वमस्ति, भूतपूर्व इति पूर्वं भूतः इति समासः, पूर्वं भूतः भूतपूर्वः इति। सः विषयः अत्र नास्ति। अत्र भूतपूर्वे अर्थे चरट् इति प्रत्ययः भवति। भूतपूर्वे वर्तमानात् प्रातिपदिकात्, भूतपूर्वे वर्तमानात् प्रातिपदिकात् किं भवति? स्वार्थे चरट् प्रत्ययः स्यात् इत्यर्थः। चरट् प्रत्ययः स्यात् इत्यर्थः। भूतपूर्वे वर्तमानात् प्रातिपदिकात् स्वार्थे चरट् प्रत्ययः। पश्यतु, तत्र स्पष्टमस्ति भो। अर्थात् पूर्वं तथा आसीत् एवं। यदा यदा पश्यतु, यदा आढ्यो भूतपूर्वः, आढ्यो भूतपूर्वः, पूर्वं सः आढ्यः आसीत्, धनवान् आसीत्। आढ्यः इत्युक्ते धनवान्, आढ्यः इत्युक्ते धनवान्। पूर्वं सः धनवान् आसीत् इत्यर्थे आढ्यो भूतपूर्वः, आढ्यो चरट्। चरट् मध्ये टकारः इत् भवति, टकारः इत् भवति। आढ्यचर, आढ्यचर इत्युक्ते पूर्वं धनिकः आसीत् इत्यर्थः। आढ्यचरः, प्राचार्यचरः इत्यादि प्रयोगाः भवन्ति। प्राचार्यचरः, प्राध्यापकचरः, प्रोफेसर्, प्राध्यापकचरः, सेवानिवृत्तः इत्यर्थः भवति। प्राचार्यचरः इत्युक्ते पूर्वं प्राचार्यः आसीत् सः इति, इदानीं नास्ति इति प्राचार्यचरः। स्पष्टमस्ति। अग्रे गच्छामः। षष्ठ्या रूप्य च। षष्ठ्यन्तात् भूतपूर्वे अर्थे रूप्यः स्यात्। रूप्य इति प्रत्ययः अपि भवति। सूत्रे चकारः अस्ति, चकारग्रहणेन चरट् च। षष्ठ्यन्तात् शब्दः, शब्दात् पूर्वं तु तथा नासीत्। अत्र षष्ठ्यन्तात् शब्दात् भूतपूर्वे अर्थे रूप्यः स्यात् इति। परन्तु प्रथमान्तशब्दः आसीत्, आढ्यः भूतपूर्वः। इदानीं षष्ठ्यन्तशब्दादपि भवति, किमपि सम्बन्धं दर्शयति। तत्र उदाहरणादितोपि स्पष्टं भवति। यदा पश्यतु, कृष्णस्य भूतपूर्वः गौः। कश्चन गौः पूर्वं कृष्णस्य आसीत्, इदानीं नास्ति। तर्हि कृष्णस्य इति शब्दः षष्ठ्यन्तशब्दः, तस्मात् रूप्यप्रत्ययः भवति। कृष्णरूप्यः गौः। कृष्णरूप्यः गौः इत्युक्ते कृष्णस्य भूतपूर्वः गौः इत्यर्थः। इदानीं केशवस्य स्यात्, इदानीं कृष्णस्य नास्ति। पूर्वमासीत्, इदानीं नास्ति। कृष्णस्य भूतपूर्वो गौः इत्यर्थे कृष्णरूप्यः गौः अथवा कृष्णचरः गौः। तत्र एवमस्ति, तसिलादिषु रूप्यस्य अपरिगणितत्वात् न पुंवत्। तत्र किमस्ति? तत्र किञ्चित् विशेषनियमः उक्तः। तत्र किमस्ति? तत्र वदति, एकं तु तसिलादि रूप्यप्रत्ययस्य परिगणनं तत्र नास्ति। तेन कारणेन तसिलादिषु आगृत्वसुचः सूत्रादारभ्य शुभ्रारूप्यः, तत्र शुभ्रारूप्य तस्मिन् तसिलादिषु अकृत्वसुचः इति सूत्रे तस्य गणनं नास्ति।
रूप्यप्रत्ययस्य गणनं नास्ति। रूप्यप्रत्ययस्य गणनं नास्ति इति कृत्वा शुभ्रारूप्यः इत्यत्र पुंवद्भावः नास्ति। पुंवद्भावः नास्ति। शुभ्ररूप्यः इति प्रयोगः न भवति, शुभ्रारूप्यः इत्येव भवति। कारणं तत्र पुंवद्भावविधायकं सूत्रं किमस्ति? पुंवद्भावविधायकं सूत्रमस्ति तसिलादिष्वाकृत्वसुचः इति सूत्रम्। तस्मिन् सूत्रे किं नास्ति? अयं शब्दः नास्ति शुभ्र, रूप्यप्रत्ययः नास्ति। रूप्यप्रत्ययः नास्ति इति कृत्वा तत्र पुंवद्भावः न भवति। तेन किं भवति? शुभ्रा इति स्त्रीलिङ्गरूपेण सह भवति। शुभ्रायाः भूतपूर्वः इति अर्थे शुभ्रारूप्यः। यदा शुभ्रायाः भूतपूर्वः गौः इति स्वीकरोतु। शुभ्रायाः, शुभ्रा नाम काचित् स्त्री, शुभ्रा नाम काचित् स्त्री, तस्याः भूतपूर्वः गौः इत्यर्थे शुभ्रारूप्यः इति प्रयोगः भवति। शुभ्रारूप्यः इति प्रयोगः। तर्हि इदानीं स्पष्टः स्यात् सूत्रार्थः। षष्ठ्यन्तात् भूतपूर्वे अर्थे रूप्यः स्यात् इति। चरट् प्रत्ययः अपि स्यात्, चरट् प्रत्ययः च स्यात्। कृष्णरूप्यः, कृष्णारूप्यः सिम्रन् भवति किमर्थम् अन्धकारे उपविशति? कृष्णरूप्यः, कृष्णचरः इति अस्ति। कृष्णरूप्यः विद्युत् गता वा? कृष्णचरः इति अस्ति। तसिलादिषु रूप्यस्य अपरिगणितत्वात् न पुंवत्, पुंवद्भावः न भवति। शुभ्रायाः भूतपूर्वः शुभ्रारूप्यः। अस्तु। तमप् इष्ठन् इति प्रत्ययद्वयम्। तमप् इति प्रत्ययं भवन्तः जानन्ति। तरप् तमपौ खः इति अग्रे भवति। तत् प्रथमाध्याये एक संज्ञाविधायकसूत्रमपि अस्ति। तरप् तमपौ खः। अहं तस्मिन् विषये प्रथमं वदामि। तत्र तृतीयं सूत्रं पश्यतु। तत्र घसप्ञा इति एक संज्ञाविधायकसूत्रमस्ति। तस्य प्रयोजनम् अग्रे भवति। तरप् इति प्रत्ययस्य यदा वयं वदामः निष्ठा इति, त्वाक्तवतु निष्ठा, तक्तवतु निष्ठा इति निष्ठा प्रत्ययः भवति, निष्ठा संज्ञा भवति। एवमेवं खसंज्ञा भवति कयोः द्वयोः। तरप् प्रत्ययस्य तमप् प्रत्ययस्य च का संज्ञा? खसंज्ञा अस्ति। खसंज्ञा, ख इति संज्ञा। तरप् तमपौ खः इति प्रथमाध्यायस्य प्रथमपादस्य 22तमं सूत्रमेतत् संज्ञाप्रकरणे अस्ति आरम्भे। यदा अष्टाध्याय्याम् एक संज्ञासूत्रमस्ति, तत् मनसि स्थापयतु। अग्रे लाभः, अग्रे तस्य विवरणं भवति अग्रिमसूत्रेषु। तर्हि तरप् तमपौ खः इति सूत्रम्। प्रथमस्य प्रथमपादे सूत्रमिदं। तर्हि तत्र तरप् तत्र वस्तुतः तस्य महत्त्वं किञ्चित् अधिकमस्ति। प्रथमाध्यायस्य तद् अत्यन्त किमस्ति, स्वार्थिकमपि तरपं ज्ञापयति। तत्र यदि मनोरमायां किञ्चित् विवरणमस्ति, पश्यामः अग्रे। अस्तु। अतिशायने तमपिष्ठनौ इति अग्रिमं सूत्रम्। अतिशायने तमपिष्ठनौ इति। अतिशय विशिष्टार्थवृत्तेः स्वार्थे एतौ स्तः। तत्र अतिशय विशिष्टार्थं दर्शयति। सुपर्लेटिव् डिग्री इति इंग्लिश भाषायां वदति। कस्यचित् विषयस्य सुपर्लेटिव् डिग्री दर्शयति, तदेव अतिशय विशिष्ट अर्थवृत्ति। अतिशय विशिष्ट
अर्थवृत्ति इत्युच्यते। अतिशय विशिष्ट अर्थवृत्ति इत्युक्ते तत्र एवमस्ति, प्रकर्षं प्रकर्षेण इत्यर्थं, तदेव अतिशय विशिष्ट अर्थवृत्तेः प्रकर्ष शब्दः आधिक्यं दर्शयति, अतिशयार्थकं दर्शयति, आधिक्यं न, अतिशयार्थकत्वं दर्शयति। पदमञ्जरीकारः तस्मिन् विषये वदति, तत्र यदा शुक्लतरः, यदा शुक्लम् अतिशेते इति शुक्लतरः, कृष्णम् अतिशेते इति कृष्णतरः इत्यादि शब्दाः अपि सन्ति। अतिशयनार्थे भवति, तत्र अतिशयनार्थे अत्यन्तम् अतिशयत्वं दर्शयति, तत्र वस्तुतः एवं प्रयोगः भवति। अतिशय विशिष्टार्थवृत्तेः स्वार्थे हेतौ स्तः इति उक्तम्। अयम् येषाम् अतिशयेन आढ्यः इति आढ्यतमः इति प्रयोगः। पश्यतु, अयम् येषाम् अतिशयेन आढ्यः, तत्र बहवः जनाः सन्ति, तेषां मध्ये अयम् अतिशयेन आढ्यः, एकः समूहः सम्पन्नः, तेषु एषः अधिकं सम्पन्नः इत्यर्थे आढ्यतमः इति प्रयोगः। तत्र किं दर्शयति? अतिशय विशिष्टार्थत्वं दर्शयति, केवलं विशिष्टार्थता नास्ति, अतिशायन अतिशय विशिष्टार्थत्वं दर्शयति। अयम् येषाम् अतिशयेन आढ्यः इति प्रयोगः। अयम् येषाम् अतिशयेन आढ्यः, अतिशयेन आढ्यः इति किमर्थं? सर्वे सम्पन्नाः, सर्वे आढ्याः, तेषु अयम् एषः, तेषु एषः किमस्ति? अत्यन्तम् अतिशयेन आढ्यः इत्यर्थः। तर्हि आढ्यशब्दात् तमप् प्रत्ययः, आढ्यशब्दात् तमप् इति प्रत्ययः, पकारः इत्यस्ति, पकारः इत्यस्ति। तर्हि तम इति अवशिष्यते, आढ्यतम, आढ्यतम, आढ्यतम इति प्रयोगः। प्रक्रिया तो सरला अस्ति। आढ्यतमत्व पकारस्य संज्ञा आढ्यतम, सुप्रत्यय रुक्ते विसर्गे आढ्यतमः। लघुतमः अथवा लघिष्ठः, इष्ठन् इति प्रत्ययः अपि अस्ति खलु, तस्य उदाहरणम् अस्ति। अतिशयेन लघुः, अयम् येषाम् अतिशयेन लघुः इत्यर्थे लघुशब्दात् तमप् प्रत्ययः भवति। तमप् प्रत्यये तु लघुतमः इति रूपं भवति। लघिष्ठः इति इष्टन् प्रत्ययः भवति चेत् लघु इष्टन्, नकारस्य लोपः, लघु इष्ठ, ति लोपः भवति, ति लोपः भवति तत्र। तत्र ति लोपः उ, तर्हि लघ इष्ठन्, लघिष्ठन्, लघिष्ठ इति शब्दः भवति, लघिष्ठ इति शब्दः भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे लघिष्ठः। तर्हि अत्र नियमः एवमस्ति, बहवः यत्र भवन्ति ततः एकस्य निर्धारणं करोति चेत् तमप् प्रत्ययः अथवा इष्ठन् प्रत्ययः भवति।
द्वयोः मध्ये एकस्य निर्धारणं करोति चेत् तरप् भवति, तरप् इति प्रत्ययः भवति, तद् अग्रे उच्यते। तरप् इति प्रत्ययस्य उदाहरणम् अग्रे भवति, तथा नियमः अस्ति। तिङश्च इति सूत्रं भवति अग्रे। वस्तुतः प्रातिपदिकात् भवति प्रत्ययः, अत्र विशेषविधिः अस्ति। तिङन्तशब्दादपि तमप् प्रत्ययः भवति। यदा पचति तमाम् इत्यादि प्रयोगाः भवन्ति। अतिशयेन पचति इत्यर्थे पचति तमाम् इति प्रयोगः भवति। तस्मात् विशेषविधिः। तिङः च अतिशायने इति अनुवर्तते, तमप् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् परश्च एतत् सर्वं यथापूर्वं तत्र भवति, यथापूर्वं भवति। तर्हि तत्र तिङन्तात् इति तत्र विशेषतया तद् वक्तव्यमस्ति। किमर्थम् इत्युक्ते ज्ञाप्रातिपदिकात् इत्यस्य अधिकारे भवति खलु। ज्ञाप्रातिपदिकात् इत्यस्य अधिकारे भवति चेत् प्रातिपदिकात् एते प्रत्ययाः भवन्ति, तिङन्तशब्दात् कुत्र प्रत्ययाः भवन्ति। तेन कारणेन एतस्य विशेषविधिः इति मया उक्तम्। ज्ञाप्रातिपदिकात् इत्येव भवति, विशेषावस्थायां तिङन्तशब्दात् पृथक् विधानं करोति एतेन सूत्रेण। पूर्वसूत्रात् इष्ठन् अनुवृत्ति, तत्र वस्तुतः अधिकप्रभावः नास्ति। तत्र गुणवचनप्रातिपदिकेभ्यः एव भवति, कारणं तत्र गुणवचनेभ्यः एव इष्ठन् इति प्रत्ययः भवति। तद् अजादि गुणवचनादेव इति एकं सूत्रम् अग्रे आयाति, तत्र वयं पश्यामः। तत् भवन्तः तत्र दृष्टवन्तः स्यात्। आढ्यतमः इत्यत्र इष्ठन् प्रत्ययस्य प्रयोगः न दृष्टः, लघु इत्यत्र इष्ठन् प्रत्ययस्य प्रयोगः दृष्टः। तस्य कारणं नाम इष्ठन् प्रत्ययः सामान्यतः गुणवचनादेव भवति, अन्यत्र न भवति। गुणवचनप्रातिपदिकेभ्यः एव भवति। गुणवचनं नास्ति, लघु इति गुणवचनादेव इति अग्रिमे सूत्रे भवति। तर्हि तिङन्तः क्रियावाचकः अस्ति, गुणवचनं नास्ति। तेन कारणेन तत्र तमपिष्टनौ इत्यस्य प्रभावे इष्ठन् इति प्रत्ययस्य प्रभावः कुत्र न भवति। अत्र तिङश्च इति सूत्रे तिङन्तशब्देभ्यः न भवति, कारणं ते सर्वे क्रियावाचकशब्दाः भवन्ति, न तु गुणवाचकाः, तेन न भवति इत्यर्थः। अस्तु, तिङन्तात् अतिशये द्योत्ये, तिङन्तात् अतिशये द्योत्ये तमप् प्रत्ययः स्यात् इत्यर्थः। तमप् प्रत्ययः स्यात्। तस्य उदाहरणम् एकसूत्र अनन्तरं ददाति। तरप् तमवौ खः इति अग्रिमं सूत्रं विवरणं कृतवान् अहं। तरप् तमवौ खः इति तत्र एवमस्ति। तरप् इति तमप् इति द्वयोः घसंज्ञा विधीयते। तरप् तमपौ खः प्रथमस्य, तदहम् उक्तवान्, प्रथमस्य प्रथमपादे सूत्रमिदम्। अतिशायिनिक प्रत्ययप्रकरणान्ते वस्तुतः तत्र पितौ खः इति वा तादि खः इति वा सूत्रं वक्तुं शक्नोति स्म। दीर्घसूत्रस्य आवश्यकता नासीत्। तरप् तमपौ खः इति उभयोरपि पकारः इत्यस्ति, तर्हि एवमपि वक्तुं शक्यते पितौ खः, यदा सुप्तिङन्तमिव। तादि खः इति वक्तुं शक्यते, उभयोरपि तकारः आदौ अस्ति। तर्हि एतादृशं सर्वं त्यक्त्वा
मनोरमाकारः वदति अधिशायनिकप्रत्ययप्रकरणान्ते पितौ खः तादी खः इति वा वक्तव्ये प्रकरणान्तरे पृथक् गुरुसूत्रकरणम् अत्यन्तं स्वार्थिकमपि तरवं ज्ञापयति इति। तत्र पृथक् गुरुसूत्रकरणं दीर्घसूत्रं कृतं खलु तरप्तमवौ खः इति तद् तपरनिमित्तम् अस्ति इति अग्रे ज्ञापयति तत्। तदग्रे पश्यामः वयं यत्र ज्ञापकं भवति तदा अहं सूचयिष्यामि। इदानीं वयम् अग्रे गच्छामः। तर्हि अन्ततो गत्वा संज्ञासूत्रम् अग्रिमं सूत्रमस्ति। तत्र किमेतिं अव्यय घादां वद्रव्य प्रकर्षे इति पदच्छेदेन स्पष्टं भवति। किं किं किमस्ति किम् अनन्तरम् एतत् किम् एतिं इति एकारान्तशब्दाः इति भवति। किं च एत च तिङ् च किमेतिं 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 इत्युक्ते किं च एच्च किं च एच्च किं च बहु बहु आतपः। भवतः समयः विलम्बः जातः न अद्य वर्गस्य, तेन कारणेन आतपस्य पीडा। अस्तु किमुक्तं मया? किं च एच्च तिं च अव्ययं च। तर्हि किम् एतिं अव्ययानि किमेतिं अव्ययानि किं च एच्च तिं च अव्ययं च। तेभ्यः विहितः यः घः किमेतिं अव्ययघः इति। तेभ्यः विहितः ख इत्युक्ते तरप्तमप्। तदेव किमेतिं अव्ययघ खात् तस्मात् इति खात् इत्यर्थः। अम् अमु इति प्रत्ययः विधीयते। आमु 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 इति आमु अद्रव्यप्रकर्षे इति। अद्रव्यप्रकर्षे किमेतिं अव्ययघात् आमु अद्रव्यप्रकर्षे इति पदच्छेदः। किमेतिं अव्ययघात् इत्युक्ते किं शब्दात् एकारान्तशब्दात् तिङन्तात् अव्ययात् विहितस्य ख प्रत्यय विहितात् ख प्रत्ययात् ख प्रत्ययात् इत्युक्ते तरप् अथवा तमप् प्रत्ययात् स्वार्थे इतोपि कः प्रत्ययः भवति? आमु इति प्रत्ययः भवति। द्रव्यप्रकर्षे न भवति, द्रव्यविषये न भवति। एतद् द्रव्यप्रकर्षे तु न भवति। यदा द्रव्यस्य किमपि अतिशायिकत्वं दर्शयति चेत् तत्र न भवति। यदा यदा पश्यतु तत्र उच्चैस्तमतरुः इति अस्ति। उच्चैस्तमतरुः उच्चैस्तमतरुः तरु इति द्रव्यमस्ति। तस्य प्रकर्षं दर्शयति अत्यन्तम् उन्नतः वृक्षः इति। तत्र तु अयं नियमः नास्ति।
किम एदन्तात् तिङः अव्ययात् च यः घः तदन्तात् आमुः स्यात् न तु द्रव्यप्रकर्षे इति सूत्रार्थः। किमः एदन्तात् तिङः अव्ययात् च यः घः तदन्तात् आमु इति प्रत्ययः स्यात् इत्यर्थः। न तु द्रव्यप्रकर्षे। एकैकम् उदाहरणं पश्यामः। किन्तमः इति शब्दः। किन्तमः येषाम् अतिशयेन किम् इति विग्रहवाक्यम्। वयं वदामः न कितना ज्यादा, कितना अधिक, एतदर्थे येषाम् अतिशयेन किम् इत्यर्थे अतिशायने तमविष्टनौ इति सूत्रेण किं शब्दात् तमपु प्रत्ययः। तर्हि किं तम, तस्मात् अनेन सूत्रेण आमु प्रत्ययः। आमु प्रत्यय उकारः उच्चारणार्थः आम्। तर्हि किं तम आम्, तम इत्यस्य अकारस्य लोपः किं तमा, किं तमाम् इति भवति। अनुस्वार परसवर्ण इत्यादिकं यथा पूर्वं भवति। अत्र सन्धिनियमाः भवन्ति। तत्र किं तमाम् इति तत्र किं भवति, प्रथमं किम् इति अस्ति, तस्य अनुस्वारः भवति, अनुस्वारस्य पुनः पूर्वसवर्णः भवति, क्षम्यतां परसवर्णः भवति, अनुस्वारस्य परसवर्णः इति परसवर्णः भवति। तर्हि तत्र नकारः भवति, नकारः भूत्वा किन्तमाम् इति रूपं भवति। किन्तमाम् इति। प्राह्नेतमाम् इति एकारान्तशब्दस्य उदाहरणम्। अतिशयिते पूर्वाह्ने, अतिशयिते पूर्वाह्ने इति। अतिशयिते पूर्वाह्ने इत्यर्थे प्राह्न शब्दस्य पूर्वाह्नम् इत्यर्थः। तत्र एकारान्तशब्दः। प्राह्ने तम आम्, प्राह्ने तमाम् इति। प्राह्ने प्लस् तम, प्राह्ने तम आम्, प्राह्ने तमाम् यस्यति चेत् अतिशयिता पाकक्रिया, अतिशयिता पाकक्रिया इत्यर्थे, अतिशयिता पाकक्रिया इत्यर्थे पचति तमाम्। तत्र तिङश्च इति सूत्रेण तम पचति, पचति इत्यस्मात् तम। तत्र वयं दृष्टवन्तः सूत्रं। किं सूत्रमासीत्? तिङश्च, तिङश्च इति सूत्रेण तमपु भवति। पचति तम, पचति तम, पचति तम, पचति तमाम् इति भवति। पचति तम आमु, पचति तम आम्, पचति तमाम्। तावदस्ति तत्र पचति तमाम् इति। तावदुदाहरणानि दत्त। उच्चैस्तमाम् इति अन्तिमम्। अतिशयिता आशंसनक्रिया उच्चैस्तमाम्, उच्चैस्तमाम् भवतु इति, अत्यन्तम् उपरि गच्छतु इत्यादिकम् अर्थः। उच्चैस्तमाम् इति अस्ति। उच्चैस् इति शब्दः, उच्चैस् इति शब्दात् तम, उच्चैस्तम, पुनः तस्मात् आमु, आम्, उच्चैस्तमाम् इति। द्रव्यप्रकर्षे तु उच्चैस्तमतरुः, उच्चैस्तमस्तरुः इति उक्तम्।
द्रव्यप्रकर्षः यत्र भवति तत्र आमु न भवति। अत्र तरुविषयः द्रव्यप्रकर्षः द्रव्यस्य उत्कर्षं दर्शयति। उच्चैस्तमः तरुः अत्यन्तम् उन्नतः अतिशयितः उन्नतः वृक्षः इत्यर्थे उच्चैस्तमः इति शब्दः। तस्मात् आमु न भवति। तदेव प्रत्युदाहरणं। किमर्थम् इत्युक्ते तत्र द्रव्यप्रकर्षः अस्ति इत्यर्थः। अस्तु, इदानीं वयम् अत्र तिष्ठामः।